స్టార్ట్. అందరికీ నమస్కారం. నా పేరు చిరురాశస్తి. మా అమ్మ పేరు శాంతి. మా నాన్న పేరు సుమన్ కుమార్. నేను 2వ తరగతి చదువుతున్నాను. మా మా భగవద్గీత టీచర్ పేరు రామలక్ష్మి మ్యామ్. ఈరోజు నేను చాప్టర్ చెప్పబోతున్నాను. ఓం శ్రీ పరమాత్మనే నమః. అద పంచమోऽध्यायः कर्मसन्न्यासयोगः। अर्जुन कर्म कर्मणां कृष्ण पुनर्योगं च संसति यच्छ्रेययेतयोरेकं तन्मे ब्रूहि सुनिश्चितं। श्रीभगवान् सन्न्यासकर्मयोगः निश्चयसमरावतयोस्तु कर्मसन्न्यासात् कर्मयोगो विशिष्यते। ज्ञेयः नित्यसन्न्यासी यो न द्वेष्टि न काङ्क्षति यद्वन्द्वो हि महाबाहो सुखं बन्धात् मुच्यते। सांख्ययोगो पृथग्बाधाः प्रवदन्ति न पण्डिताः एकमप्यास्थितः सम्यक् उभयोर्विन्द्यते फलम् यस्साङ्ख्ये प्राप्यते स्थानं तद्योगैरपि गम्यते। एकं साङ्ख्यं च योगं च यः पश्यति स पश्यति। సన్యాసస్తు సన్యాసస్తు మహాబాహో దుఃఖమాప్తుమయోగతః యోగయుక్తో మునిర్బ్రహ్మ న చిరేణాస్తి గచ్చతి యోగయుక్తో మునిర్బ్రహ్మ योगयुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रियः सर्वभूतात्मा कुर्वन्नपि न लिप्यते नैव किञ्चित् करोमीति युक्तो मन्ये च तत्त्ववित् पश्यन् शृण्वन् श्रुषन् जिघ्रन् अश्नन् गच्छन् स्वपश्पशन् प्रपन्नचुजन् गुण्वन् उन्मिषन् निमिषन्नपि इन्द्रियाणीन्द्रियादेषु वर्तन्त इति धारयन् ब्रह्मन्नादाय कर्माणि संगं त्यक्त्वा करोति यः लिप्यतेन स पापेन पद्मपत्रविपाम्पसा कायेन मनसा बुद्ध्या केवलैरिन्द्रियैरपि योगिनः कर्म कुर्वन्ति संगं त्यक्त्वा शुद्धये युक्तः कर्मफलं त्यक्त्वा शान्तिनाप्नोति नैष्ठिकीम् अयुक्तः कामकारेण फले सक्तो निबध्यते सर्वकर्माणि मनसा सन्न्यस्यास्ते सुखं वशी नवद्वारे पुरे देहि नैव कुर्वन् न कारयन् न कर्तृत्वं न कर्माणि लोकस्य च ददि प्रभुः न कर्मफलसंयोगं स्वभावस्तु प्रवर्तते नादत्ते कस्यचित् पापं न चैव सुकृतं विभुः अज्ञानेनावृतं ज्ञानं तेन मुह्यन्ति जन्तवः ज्ञानेन तु तदज्ञानं येषां नाशितमात्मनः तेषामादित्यवज्ञानं प्रकाशयति तत्परम् तत्बुद्धयस्तदात्मानः तन्निष्ठात् तत्परायणाः गच्छन्त पुनरावृत्तिं ज्ञाननिर्धूतकल्मषाः विद्याविनयसम्पन्ने ब्राह्मणे गविहस्तिनि सुनिचैव सुपाके च पण्डिताः समदर्शिनः इहैव तर्कितः सर्गः येषां साम्ये स्थितं मनः निर्दोषं हि समं ब्रह्म तस्मात् ब्राह्मणि ते स्थिताः न प्रहुष्ये प्रियं प्राप्य नोद्विजेत् प्राप्यश्चाप्रियं स्थिरसम्मूढः ब्रह्मविद् ब्रह्मनिस्थितः बाह्यस्पर्शेष्वशक्तात्मा विन्दत्यात्मनि यः सुखं स ब्रह्मयोगयुक्तात्मा सुखमक्षयमश्नुते एहि संस्पर्शजा भोगाः दुःखयोनय एव ते आद्यन्तवन्तः कौन्तेय रतेषु रमते बुधः शक्नोति हैव यस्तोडुं प्राक्शरीरपि मोक्षणात् कामक्रोधोद्भवं वेगं स युक्तः स सुखी नरः योऽन्तः सुखोऽन्तरं रामः तदान्तर्ज्योतिरेव यः
स योगी ब्रह्मनिर्वाणं ब्रह्मभूतोऽधि गच्छति लभन्ते ब्रह्मनिर्वाणं ऋषयः क्षीणकल्मषाः छिन्नद्वैतायतात्मानः सर्वभूतहिते रताः काम क्रोधो काम కామ క్రోధ काम వియుక్తానాం क्रोध कामक्रोधवियुक्तानां यतीनां यतचेतसा अपितो ब्रह्मनिर्वाणं वर्तते विदितात्मनां स्पर्शां कृत्वा बहिर्बाह्य चक्षुश्चैवान्तरे भ्रुवोः प्राणापानो समो कृत्वा नास्याभ्यन्तरचारिणौ एतेन्द्रियमनोबुद्धिः मुनिर्मोक्षपरायणः विगते चापयक्रोधः यत्सदा मुक्त एव सदा भोक्तारम्यज्ञतपसां सर्वलोकमहेश्वरं योऽन्तः సుహృదం సర్వభూతానాం ज्ञातृहृदं सर्वभूतानां यत्ति జ్ఞాత్వా ज्ञात्वा मां शान्तिमुच्यते ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मसन्न्यासयोगो नाम पञ्चमोऽध्यायः। బాగా చెప్పావు లాస్య ఇంకొంచెం మెమరైజ్ చేయనా అలాగే ఇది చూడు 28 శ్లోకాలు అదేంటిది విగతేచ్ఛాభయ క్రోధ యస్సదా ముక్త ఏవ సహ కరెక్ట్ గా చెప్పాలి అది ఏవ సహ అని సరేనా ఇంకొంచెం మెమరైజ్ చేయ కన్ఫ్యూజెస్ ఉండవు సరేనా జై గురుదత్త నాన్న జయ గురుదత్త.